श्री परमात्मने नमः। अथ श्रीमद्भगवद्गीता अथ नवमोऽध्यायः। राजविद्या राजगुह्ययोगः। श्रीभगवानुवाच इदं तु ते गुह्यतमं प्रवक्ष्याम्यनसूयवे ज्ञानविज्ञानसहितं यज्ञात्वा मोक्ष्यसे शुभात्। राजविद्या राजगुह्यं पवित्रमिदमुत्तमम् प्रत्यक्षावहमन्धर्म्यं सुसुखं कर्तुमव्ययम्। अश्रद्धधानाः पुरुषाः धर्मस्यास्य परन्तप अप्राप्यमान् निवर्तन्ते मृत्युसंसारवर्त्मनि। मया ततमितं सर्वं जगदव्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चाहन्तेष्वस्थितः न च मत्स्थानि भूतानि पश्य मे योगमैश्वरम्। भूतभृन्न च भूतस्थः ममात्मा भूतभावनः यथाकाशास्थितो नित्यं वायुः सर्वत्र गोमहान् तथा सर्वाणि भूतानि मत्स्थानीत्युपधारय। सर्वभूतानि कौन्तेय प्रकृति यान्ति मामिकाम् कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम्। प्रकृतिं स्वमावष्टभ्य विसृजामि पुनः पुनः। भूतग्राममिमं कृत्स्नम् अवशं प्रकृतेर्वशात् न च मान्तानि कर्माणि निबध्नन्ति धनञ्जय। उदासीनवदासीनम् असत्तन्तेषु कर्मसु मयाध्यक्षेण प्रकृतिः सूयते सचराचरम्। हेतुनानेन कौन्तेय जगद्विपरिवर्तते अवजानन्ति मां मूढाः मानुषीं तनुमाश्रितम् परं भावमजानन्तः मम भूतमहेश्वरम्। मोघाशामोघकर्मणाः मोघज्ञानाविचेतसः राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिताः। महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः भजन्त्यनन्यमनसः ज्ञात्वा भूतादिमव्ययम्। सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते। ज्ञानयज्ञेन चाप्यन्ये यजन्तो माम् उपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम्। अहङ्क्रतरः यज्ञः स्वदाहमहमौषधम् मन्त्रोऽहमहमेवाज्यम् अहमग्निरहं हुतम्। पिताहमस्य जगतः माता धाता पितामहः वेद्यं पवित्रमोङ्कारः ऋक्सामयजुरेव च। गतिर्भर्ता प्रभुः साक्षी निवासः शरणं सुहृत् प्रभवः प्रलयस्थानं निधानं बीजमव्ययम्। तपाम्यहमहौ वर्षं निगृह्णाम्युत्सृजामि च अमृतं चैव मृत्युश्च सदसच्चाहमर्जुन। त्रैविद्या मां सोमपाः भूतपापाः यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान्।
ते तं भुक्त्वा स्वर्गलोकौ विशालम् श्रीणे पुण्ये मर्त्यलोकौ विशन्ति एवं त्रयी धर्ममनुप्रपन्नाः गतागतं कामकामा लभन्ते अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् येऽप्यन्यदेवता भक्ताः यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेय यजन्त्यविधिपूर्वकम् अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तत्त्वेनातश्चयवन्ति ते यान्ति देवव्रता देवान् पितॄन् यान्ति पितृव्रताः भूतानि यान्ति पूतेज्याः यान्ति मध्याजिनोऽपि माम् पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्त्युपहृतम् अश्नामि प्रयतात्मनः यत्करोषि यदश्नासि यज्जुहोषि तदासि यत्तपस्यसि कौन्तेय तत्कुरुष्व मदर्पणम् शुभाशुभफलैरेवं मोक्ष्यसे कर्मबन्धनैः सन्न्यासयोगयुक्तात्मा विमुक्तो मामुपैष्यसि समोऽहं सर्वभूतेषु न मे द्वेषोऽस्ति न प्रियः ये भक्ति तु मां भक्त्या मयि ते तेषु चाप्यहम् अपि चेत्सु दुराचारः भजते मामनन्यभाक् साधुरेव मन्तव्यः सम्यक् व्यवसितो हि सः क्षिप्रं भवति धर्मात्मा शश्वच्छन्ति निगच्छति कौन्तेय प्रतिजानीहि न मे भक्तः प्रणश्यति मां हि पार्थौ व्यपाश्रित्य येऽपि स्युः पापयोनयः स्त्रियो वैश्यास्तथा शूद्राः तेऽपि यान्ति परां गतिम् किं पुनर्ब्राह्मणाः पुण्याः भक्ता राजर्षयस्तथा अनित्यम् असुकुल्लोकम् इमं प्राप्य भजस्व मां मन्मना भव मद्भक्तः मद्याजी मां नमस्कुरु मामे वैष्यसि युक्त्वैवम् आत्मानं मत्परायणः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे राजविद्या राजगुह्ययोगो नाम नवमोऽध्यायः। Nice beginning. धन्यवादः। Little small mistakes were there. आं भगिनि। Okay. आं भगिनि। Like in the first pada, first shloka, first pada. आं भगिनि। इदं तु ते गुह्यतमम्। भगिनि। आं भगिनि। तु ते अनुस्वारः। अस्तु आं भगिनि। इदं तु ते गुह्यतमम्। And sixth shloka, first pada. Fifth sloka. Sixth. आं भगिनि। First. यदाकाशस्थितो नित्यम्। यथाकाशस्थितो नित्यम्। आं भगिनि। यथाकाशस्थितो नित्यम्। That is Sha, it's not Sha. आं भगिनि। आकाशस्थितो। Eighth shloka, first pada. आं भगिनि।
प्रकृतिं स्वामवष्टभ्य Vashtabhya Madalla, you said ओ दीर्घ சொன்னேன். ओके ओके भाई அப்புறம் 12th ஸ்லோகா ஃபர்ஸ்ட் பாதா हाँ भाई मोघाशामोघकर्माणः மோகாஷா மோக கர்மாணஹ मोगा கர்மாணாஹ हाँ भाई मोघाशामोघकर्मणः கர்மாணஹ हाँ बहिनी मोघाशामोघकर्माणः கர்மாணஹ कर्माणः 12th ஸ்லோகா தேர்ட் பாதா थर्ड वन प्रकृतिं सारी बहिनी राक्षसीमासुरीं चैव ஆசுரீன் சைவ राक्षसीमासुरीं चैव ரீ தீர்க்கா आं बहिनी 16th ஸ்லோகா ஃபர்ஸ்ட் பாதா अहं क्रतुरहै यज्ञः அஹங் கிரதுரகை आं बहिनी अहं क्रतुरहै यज्ञः and 16th ஸ்லோகா செகண்ட் பாதா स्वदाहमहमौषधम् ஸ்வதாக மக स्वदाहमहमौषधम् okay and 24th ஸ்லோகா fourth பாதா 24 तत्त्वेनातश्च यवन्ति ते இன்னும் न तु मामभिजानन्ति तत्त्वेनातश्यवन्ति ते न तु मामभिजानन्ति तत्त्वेनाश्च यवन्ति ते नातश्च यवन्ति ते नातश्यवन्ति ते and 25th श्लोका second pada देवयान्ति देववृति पितॄन्यान्ति पितृव्रताः and 31st श्लोका second pada शश्वच्छान्तिं निगच्छति शश्वच्छान्तिं निगच्छति and 33 third pada third pada அனித்யமசுகல்லோகம் இமம் அந்த இடத்துல ஏதோ ஒரு மிஸ்டேக் விட்டு அனித்யமசுகல்லோகம் இமம் பிராப்ய பஜஸ்வ மாம் अनित्यमसुखल्लोकम् इमं प्राप्य भजस्व माम् very good and 34th shloka second pada मद्याजी मां नमस्कुरु मद्याजी मां मद्याजी मां नमस्कुरु मद्याजी दीर्घा नमस्कुरु okay okay. धन्यवाद yeah listen to this one and practice okay हाँ बहन sure धन्यवाद नमस्ते भगिनी नमस्ते भगिनी ओम श्री परमात्मने नमः श्रीमद्भगवद्गीता अथ नवमोऽध्यायः राजविद्या राजगुह्ययोगः श्रीभगवानुवाच इदं तु ते गुह्यतमं प्रवक्ष्याम्यन्न ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्ष्यसे शुभात् राजविद्या राजगुह्यं पवित्रमिदमुत्तमं प्रत्यक्षावगमं धर्म्यं
सुसुखं कर्तुमव्ययम् अश्रद्धदानाः पुरुषाः धर्मस्यास्य परन्तप अप्राप्यमा निवर्तन्ते मृत्युसंसारवर्त्मनि मया तदमिदं सर्वं जगदव्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चाहन्तेष्वस्थितः न च मत्स्थानि भूतानि पश्य मे योगमैश्वरम् भूतभृन्न च भूतस्थः ममात्मा भूतभावनः यथाकाशस्थितो नित्यं वायुः सर्वत्र गोमहान् तथा सर्वाणि भूतानि मस्तानीत्युपधारय सर्वभूतानि कौन्तेय प्रकृतियान्ति मामिकां कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम् प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृत्स्नम् अवश्यं प्रकृतेर्वशात् न च मान्तानि कर्माणि निबध्नन्ति धनञ्जय उदासीनवदासीनम् असक्तं तेषु कर्मसु मया दक्षेण प्रकृतिः सूयते सचराचरम् हेतुनानेन कौन्तेय जगत् विपरिवर्तते अवजानन्ति मां मूढाः मानुषीं तनुमाश्रितं परं भावमजानन्तः मम भूतमहेश्वरम् मोघाशामोघकर्माणाः मोघज्ञानाविचेतसः राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिताः महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः भजन्त्यनन्यमनसः ज्ञात्वा भूतादिमव्ययम् सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः नमस्यन्तश्च मान् भक्त्या नित्ययुक्ता उपासते ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम् अहं क्रतुरहैयज्ञः स्वदाहमहमौषधम् मन्त्रोऽहमहमेवाद्यम् अहमग्निरहं हुतम् पिताहमस्य जगतः माता धाता पितामहः वेद्यं पवित्रमोङ्कारः ऋक्सामयजुरेव च गतिर्भर्ता प्रभुः साक्षी निवासः शरणं सुहृत् प्रभवः प्रलयस्थानं निधानं बीजमव्ययम् तपाम्यहमहं वर्षं निगृह्णाम्युत सृजामि च अमृतं चैव मृत्युश्च सदसच्चाहमर्जुन त्रैविद्या मां सोमपाः पूतपापाः यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देव भोगान् ते तं भुक्त्वा स्वर्गलोकौ विशालम् क्षीणे पुण्ये मर्त्यलोकौ विशन्ति एवं त्रयी धर्ममनुप्रपन्नाः गतागतं कामकामा लभन्ते
अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। ये येऽप्यन्यदेवता भक्ताः यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेय यजन्त्यविधिपूर्वकम्। अहं हि सर्व अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मां भिजानन्ति तत्त्वेनात्यश्च्यवन्ति ते। यान्ति देवव्रता देवान् पितॄन् पितॄन् पितृव्रताः भूतानि यान्ति भूतेज्यः यान्ति मद्याजिनोऽपि माम्। पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्त्युपहृतम् अश्नामि प्रयतात्मनः। यत्करोषि यदश्नासि यज्जुहोषि ददासि यत्तपस्यासि कौन्तेय तत् कुरुष्व मदर्पणम्। शुभाशुभफलैर्येवं मोक्ष्यसे कर्मबन्धनैः सन्न्यासयोगयुक्तात्मा विमुक्तो मामुपैष्यसि। समोऽहं सर्वभूतेषु न मे द्वेष्योऽस्ति न प्रियः। ये भजन्ति तु मां भक्त्या मयि तेषु चाप्यहम्। अपि चेत् सुदुराचारः भजते मां ननन्यभाक् साधुरेव स मन्तव्यः। सम्यक् व्यवसितो हि सः क्षिप्रं भवति धर्मात्मा शश्वच्छान्तिं निगच्छति। कौन्तेय प्रतिजानीहि न मे भक्तः प्रणश्यति मां हि पार्थव्यपाश्रित्य। येऽपि स्युः पापयोनयः स्त्रियो वश्यास्तथा शूद्राः तेऽपि यान्ति परां गतिम्। किं पुनर्ब्राह्मणाः पुण्याः भक्ता राजर्षयस्तथा अनित्यमसुकल्लोकम् इमं प्राप्य भजस्व माम्। मन्मना भव मद्भक्तः मद्याजी मां नमस्कुरु मामे वैश्यसि युक्त्वैवम् आत्मानं मत्परायणः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे राजविद्या राजगुह्यो योगो नाम नवमोऽध्यायः। Nice recitation, Bhagini. Okay, thank you. Small mistakes are there. And the third shloka, first pada. अश्रद्धधानाः पुरुषाः. And the 12th shloka, first pada. मोघाशामोघकर्माणाः. Karmanaha. मोघाशामोघकर्माणः. Karmanaha. Okay. And the 14th shloka, second pada. नमस्यन्त्यश्च मां भक्त्या. Namasyantascha mam bhaktya. Okay. Namasyantascha mam bhaktya. नमस्यन्त्यश्च
च मां भक्त्या. Bhaktya. And the 19th shloka, second pada. निगृह्णाम्युत्सृजामि च. Nigrihnam yutsujami cha. निगृह्णाम्युत्सृजामि च. Very good. And 24th shloka, third pada. Third pada. Third pada. न तु मामभिजानन्ति. Natu maamapi. Okay. न तु मामपि बि. Natu maamabhijananti. न तु मामभिजानन्ति. Okay. And 25th shloka, second pada. भूतानि यान्ति भूतेज्याः. No, second pada. Okay. देवान् पितॄन् यान्ति देवव्रता देवान् पितॄन् यान्ति पितृव्रताः. Ru is dirgha. पितॄन् यान्ति पितृव्रताः. And 27th shloka, third pada. संन्यासयोगयुक्तात्मा. 27th third pada. Yattapasyasi kaunteya. यत्तपस्यसि कौन्तेय तत्कुरु. Rasva. C is Rasva. Okay. तपस्यसि. Yasi. And 30th shloka, second pada. Second pada. Okay. Bhajate mamananyabhak. Now it's correct. Okay. Thank you. Okay, thank you. Thank you. ॐ श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ नवमोऽध्यायः। राजविद्या राजगुह्ययोगः। श्रीभगवानुवाच इदं तु ते गुह्यतमं प्रवक्ष्याम्यनसूयवे ज्ञानविज्ञानसहितं यज्ञात्वा मोक्षसे शुभात्। राजविद्या राजगुह्यं पवित्रमिदमुत्तमं प्रत्यक्षावगमन्धर्म्यं सुसुखं कर्तुमव्ययम्। अश्रद्धधाना पुरुषाः धर्मस्यास्य परन्तप अप्राप्यमानि वर्तन्ते मृत्युसंसारवर्त्मनि। मया ततमिदं सर्वं जगदव्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चाहन्तेष्वस्थितः न च मत्स्थानि भूतानि पश्य मे योगमैश्वरम्। भूतभ्रन्ना च भूतस्थः ममात्मा भूतभावनः यथाकाशस्थितो नित्यं वायुः सर्वत्र गोमहान् तथा सर्वाणि भूतानि मत्स्थानीत्युपधारय। सर्वभूतानि कौन्तेय प्रकृति यान्ति मामिकां कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहं प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः। भूतग्राममिमं कृष्णम् अवशं प्रकृतेर्वशात् न च मान्तानि कर्माणि निबध्नन्ति धनञ्जय। उदासीनवदासीनम् असक्तं तेषु कर्मसु मयाध्यक्षेण प्रकृतिः सूयते सचराचरम्
येदु नानेन कौन्तेय जगद्विपरिवर्तते अवजानन्ति मां मूढाः मानुषिन्दनुमाश्रितं परं भावमजानन्तः ममाभूतामगेश्वरं मोहाशामोहकर्माणः मोहज्ञानविचेतसः राक्षसीमासुरीं चैव प्रकृतिं मोगिनीं श्रिताः महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः भजन्त्यनन्यमनसः ज्ञात्वा भूतादिमव्ययम् सततं कीर्तयन्तो मां यदन्तश्च दृढौ व्रताः नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उभाषते ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुभाषते एकत्वेन पृथक्त्वेन बहुधा विश्वतोमुखम् अहं क्रतुरहैयज्ञः स्वताहमगमौषधम् मन्त्रोऽगमगमे वाज्यम् अहमग्निरगं हुतं पितागमस्य जगतः माता दाता पितामहः वेद्यं पवित्रमोङ्कारः वृक्षामयजुरेव च गतिर्भर्ता प्रभु साक्षी निवासशरणं सुहृद् प्रभव प्रलयस्थानं निदानं बीजमव्ययम् तपाम्यहमहौ वर्षं निगृह्णाम्युत्सृजामि च अमृतं चैव मृत्युश्च सदसच्छागमर्जुन त्रैविद्यमां सोमः पूतपापा यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देव भोगान् तेदं भुक्त्वा स्वर्गलोकौ विशालं क्षीणे पुण्ये मर्त्यलोकौ विशन्ति एवं त्रयी धर्मम् अनुप्रपन्नाः कदागदं कामकामा लभन्ते अनन्यश्चिन्तयन्तो मां ये जना पर्युपासते तेषानित्याभियुक्तानां योगक्षेमं वहाम्यहम् येऽप्यन्यदेवता भक्ताः यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेय जयन्त्य विधिपूर्वकम् अहं मे सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तत्त्वेनादर्श्यवन्ति ते यान्ति देववृता देवान् पितॄन् यान्ति पितृवृताः भूतानि यान्ति भूतेज्याः यान्ति मद्याजिनोऽपि मां पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदगं भक्त्युपकृतम् अस्नामि प्रयतात्मनः यत्करोसि यदस्नासि यज्जुहोसि तदासि यत्तपश्यति कौन्तेय तत्कुरुष्व मदर्पणम् शुभाशुभफलैरेवं मोक्षसे कर्मबन्धनैः सन्न्यासयोगयुक्तात्मा विमुक्तो मामुपैष्यति समोहं सर्वभूतेषु न मे द्वेषोऽसि न प्रियः ये भजन्ति तु मां भक्त्या मयि ते तेषु चाप्यहम् अपि चेषु दुरासारः भजते मामनन्यभाक् साधुरेव स मन्दव्यः सम्यक् व्यवसितो हि सः क्षिप्रं भवति धर्मात्मा सस्वच्छान्तिं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्तः प्रणश्यति माहि पार्थव्यवसृत्य येभिः स्युः पापयोनयः श्रियो वैश्यास्तथा शूद्राः तेभिः यान्ति पराङ्गतिं किं पुनः ब्राह्मणः पुण्याः
भक्ता राजस्य यस्तथा अनिश्यमसुगल्लोकम् इमं प्राप्य भजस्व मां मन्मना भव मद्भक्तः मत्याजी मां नमस्कुरु मामे वैश्यसि युक्तैवम् आत्मानामत्परायणः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे राजविद्या राजगुह्ययोः नाम नवमोऽध्यायः। Nice, Begani. Thank you, ma'am. You focus your this one correctly. The pace is not good. Okay. And certain small mistakes are there. In certain cases, no, for Sha, you are reciting Sa. Okay. So that you have to take care. Okay, ma'am. Okay. And one more thing is that Tha also in certain places, no, some mistakes are coming. Okay. Okay. Hmm? I will get. That you have to take care. And the fifth shloka, third pada, you recite. Bhuda Brahma cha Budhastaha. Bhuta Brahma cha. Na cha illa, na. Bhuda Brahma cha Budhastaha. Na dirga illa. Na vandu hrasva. Bhuda Brahma cha Budhastaha. Bhuta Brahma cha Bhutastaha. Bhuda Brahma cha Budhastaha. Sixth shloka, fourth pada. Sixth sloka. Fourth pada. Mastani tyupadaraya. Agni is dirga. Mastani tyupadaraya. Daraya. Yal. Daraya. Daraya. Mastani tyupadaraya. Daraya. Ninth shloka, second pada. Nibadnandi Dhananjaya. Nibadnanti. Nibadnanti Dhananjaya. அங்க கொஞ்சம் இழுத்தல்னா அப்ப கொஞ்சம் அது தீர்க்கா மாதிரி தெரியுது. சரியா? Nibadnandi Dhananjaya. Nibadnanti Dhananjaya. Nibadnanti Dhananjaya. Dhananjaya. Okay. 11th shloka, second pada. Second pada. Manushin Mashritam. Manushin. Shin, dirgha. Manushin Mashritam. Okay. And 11th shloka, fourth pada. Mama Bhuta Maheshwaram. Mama Bhuta Maheshwaram. And 15th shloka, second pada. Yajando Mamupashate. Mamupasate. Sa. Yajando Mamupasate. Pasate. Okay. Pasate. And the 17th shloka, fourth pada. Rikshamaya Jurevacha. Ruksama. Sa. Ruksamaya Durevacha. And 21st shloka. 21st. Full ma'am? First pada. First one. Tetham Bhuktva Swargalogo. Tetham Bhuktva Swargalogo. Traividya mam somapa puta papaha. A1 Trai Dharmama. First. Traividya mam somapa puta papa. Yagnairishwa. Papa. Aha varnama. Papaha. Okay. And 21st shloka, third pada. Third pada. Evan Trai Dharmam Anuprapannaha. Evan Trai Dharmam Anuprapannaha.
एवं त्रैधर्मम् अनुब्रवण्णाः अनुप्रपन्नाः அங்க விசர்க்கம் இருக்காங்க. अनुप्रपन्ना 22nd श्लोका फर्स्ट पादा. अनन्या चिन्तयन्तो माम् अनन्याश. अनन्या चिन्तयन्तो माम्. And 32 first pada. 32 first pada. मामे पार्थौ व्यवसित्य व्यपाश्रित्य. मां हि पार्थ व्यपाश्रित्य. मामे पार्थौ व्यवसित्य. And 33 fourth pada. इमं प्राप्य भजव्य माम् भजस्व. इमं प्राप्य भजस्व माम्. Okay. நிதானமா சொல்லுங்க, தப்பு வராது. சரியா? Okay. 34th fourth pada. आत्मानं मत्परायणः. आत्मानं मत्परायणः. आत्मानं मत्परायणः. Okay. Okay. So you listen to the recording and then practice. Okay, man. Thank you. Okay. Thank you. Thank you. Thank you. नमस्ते भगिनी. नमस्ते बहन. ओम श्री परमात्मने नमः. श्रीमद्भगवद्गीता अथ नवमोऽध्यायः. राजविद्या राजगुह्ययोगः. श्रीभगवानुवाच इदं तु ते गुह्यतमं प्रवक्ष्याम्यनसूयवे. ज्ञानौ विज्ञानसहितं यज्ञात्वा मोक्ष्यसे शुभात्. राजविद्या राजगुह्यं पवित्रमिदमुत्तमं. प्रत्यक्षावगमन् धर्म्यं सुसुखं कर्तुमव्ययम्. अश्रद्दधाना पुरुषाः धर्मस्यास्य परन्तप. अप्राप्यमान्निवर्तन्ते मृत्युसंसारवर्त्मनि. मया ततमिदं सर्वं जगदव्यक्तमूर्तिना. मत्स्थानि सर्वभूतानि न चाहन्त्येष्वस्थितः. न च मत्स्थानि भूतानि पश्य मे योगमैश्वरम्. भूतभृन्न च भूतस्थः ममात्मा भूतभावनः. यथाकाशस्थितो नित्यं वायुः सर्वत्र गोमहान्. तथा सर्वाणि भूतानि मत्स्थानीत्युपधारय. सर्वभूतानि कौन्तेय प्रकृति यान्ति मामिकाम्. कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम्. प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः. भूतग्राममिमं कृत्स्नम् अवशं प्रकृतेर्वशात्. न च मान्तानि कर्माणि निबध्नन्ति धनञ्जय. उदासीनवदासीनम् असक्तं तेषु कर्मसु. मयाध्यक्षेण प्रकृतिः सूयते सचराचरम्. हेतुनानेन कौन्तेय जगद्विपरिवर्तते. अवजानन्ति मां मूढाः मानुषीं तनुमाश्रितम्. परं भावमजानन्तः मम भूतमहेश्वरम्. मोघाशामोघकर्माणः मोघज्ञानाविचेतसः. राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिताः. महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः. भजन्त्यनन्यमनसः ज्ञात्वा भूतादिमव्ययम्. सततं कीर्तयन्तो मां यतन्तश्च दृढौ व्रताः. नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते. ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते. एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम्.
अहं क्रतुरहैयज्ञः स्वधाहमहमौषधम् मन्त्रोऽहमहमेवाद्यम् अहमग्निरहं हुतम् पिताहमस्य जगतः माता धाता पितामहः वेद्यं पवित्रं ओङ्कारः ऋक्सामयजुरेव च गतिर्भर्ता प्रभुः साक्षी निवासः शरणं सुहृत् प्रभवः प्रलयस्थानं निधानं बीजमव्ययम् तपाम्यहमहौ वर्षं निगृह्णामि सृजामि च तपाम्यहमहौ वर्षं निगृह्णाम्युत्सृजामि च अमृतं चैव मृत्युश्च तदसच्चाहमर्जुन त्रैविद्या मां सोमपाः पूतपापाः यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देव भोगान् ते तं भुक्त्वा स्वर्गलोकौ विशालम् क्षीणे पुण्ये मर्त्यलोकौ विशन्ति एवं त्रयी धर्ममनुप्रपन्नाः गतागतं कामकामा लभन्ते अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमौ वहाम्यहम् येऽप्यन्यदेवता भक्ताः यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेय यजन्त्यविधिपूर्वकम् अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तत्त्वेनातश्च्यवन्ति ते यान्ति देवव्रता देवान् यान्ति देवव्रता देवान् पितॄन्यान्ति पितृव्रताः भूतानि यान्ति भूतेज्याः यान्ति बध्याजिनोऽपि माम् पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्त्युपहृतम् अश्नामि प्रयतात्मनः यत्करोषि यदश्नासि यज्जुहोषि ददासि यत्तपस्यसि कौन्तेय तत्कुरुष्व मदर्पणम् शुभफलैरेवं मोक्ष्यसे कर्मबन्धनैः सन्न्यासयोगयुक्तात्मा विमुक्तो मामुपैष्यसि समोऽहं सर्वभूतेषु न मे द्वेष्योऽस्ति न प्रियः ये भजन्ति तु मां भक्त्या मयि तेषु चाप्यहम् अपि चेत् सुदुराचारः भजते मामनन्यभाक् साधुरेव समन्तव्यः सम्यग् व्यवसितो हि सः क्षिप्रं भवति धर्मात्मा शश्वच्छान्तिं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्तः प्रणश्यति मां हि पार्थौ व्यपाश्रित्य येऽपि स्युः पापयोनयः स्त्रियो वैश्यास्तथा शूद्राः तेऽपि यान्ति परां गतिम् किं पुनर्ब्राह्मणाः पुण्याः भक्ता राजर्षयस्तथा अनित्यमसुखल्लोकम् इमं प्राप्य भजस्व माम् मन्मना भव मद्भक्तः मद्याजी मां नमस्कुरु मामे वैष्यसि युक्त्वैवम् आत्मानं मत्परायणः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे राजविद्या राजगुह्ययोगो नाम नवमोऽध्यायः।
Very nice. Excellent, Bhagini. Excellent. No mistakes. Thank you, Bhagini. Thank you very much. You recited very well. Thanks a lot. Thank you, Bhagini. Thanks a lot, Bhagini. ಧನ್ಯವಾದ. Excellent recitation. Okay. Thank you, Bhagini. Okay. Thank you.